Hare Krishna, everyone. We are learning Srimad Bhagavatam, important verses. We have completed Canto 1 and 2 important verses. We have completed 2 verses in Canto 3. We learn further. So repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. 3.5.13 Sa Shraddadhanasya Vivardhamana Viraktim Anyatra Karoti Pumsaha Harehe Pada Anusmriti Nirvrutasya Samasta Dukkha Apyayam Ashu Datte Sa Shraddadhanasya Vivardhamana Viraktim Anyatra Karoti Pumsaha Hare Padanusmriti Nirvrutasya Samasta Dukkapyayam Ashu Dhatte. दो लाइन सा श्रद्धानस्य विवर्धमाना विरक्तिम अन्यत्र करोति पुंसः हरे पदानुस्मृति निर्वृतस्य समस्त दुःखाप्ययम् आशु धत्ते पूरा श्लोक साश्रद्धानस्य विवर्धमाना विरक्तिम अन्यत्र करोति पुंसः हरे स्मृति निर्वृतस्य समस्त दुःखाप्ययम् आशु धत्ते Translation: For one who is anxious to engage constantly in hearing such topics, Krishna Katha gradually increases his indifference towards all other things. Such constant remembrance of the lotus feet of Lord Krishna by the devotee who has achieved transcendental bliss please resist talking in between. Who has achieved transcendental bliss vanquishes all his miseries without delay.
ट्यून में सीखेंगे। सा श्रद्धदानस्य विवर्धमाना श्रद्धानस्य विवर्धमाना सा श्रद्धदानस्य विवर्धमाना श्रद्धानस्य विवर्धमाना विरक्तिम् अन्यत्र करोति पुंसः विरक्तिम् अन्यत्र करोति पुंसः अरे पदानुस्मृति निर्वृतस्य अरे पदानुस्मृति निर्वृतस्य समस्त दुःखाप्ययम् आशुधत्ते समस्त दुःखाप्ययम् आशुधत्ते दो लाइन टुगेदर। सा श्रद्धधानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः सा श्रद्धधानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरे पदानुस्मृति निर्वृतस्य समस्त दुःखाप्ययमाशुधत्ते हरे पदानुस्मृति निर्वृतस्य समस्त दुःखाप्ययम् आशुधत्ते हरे पूरा श्लोक अच्छा से सुनकर दोहराना। सा श्रद्धदानस्य विवर्धमाना विरक्तिम् अन्यत्र करोति पुंसः हरे पदानुस्मृति निर्वृतस्य समस्त दुःखाप्ययमाशुधत्ते One more time. सा श्रद्धधानस्य विवर्धमाना विरक्तिमन्यत्र करोति पुंसः हरे पदानुस्मृति निर्वृतस्य समस्त दुःखाप्ययमाशुधत्ते Next verse 3.5.41. Repeat after me. Marganti
यत् ते मुख पद्म नीडैः छन्दः सुपर्णैः ऋषयः विविक्ते यस्य आघ मर्ष उद तरित् वरायाः पदं पदं तीर्थपदः प्रपन्नाः लाइन बाय लाइन मार्गन्ति यत्ते मुखपद्मनीडैः छन्दः सुपर्णैर्ऋषयो विविक्ते यस्याघमर्षोद सरिद्वरायाः यस्याघमर्षोद सरिद्वरायाः पदं पदं तीर्थपद प्रपन्नाः दो लाइन मार्गन्ति यत्ते मुख पद्मनीडैः छन्दः सुपर्णैर्ऋषयो विविक्ते यस्याघमर्षोद सरिद्वरायाः पदं पदं तीर्थपद प्रपन्नाः पूरा श्लोक मार्गन्ति यत्ते मुखपद्मनीडैः छन्दः सुपर्णैर्ऋषयो विविक्ते यस्याघमर्षोद सरिद्वरायाः पदं पदं तीर्थपद प्रपन्नाः Translation: The lotus feet of the Lord are by themselves the shelter of all places of pilgrimage. The great clear-minded sages, carried by the wings of the Vedas, always search after the nest of your lotus-like face. Some of them surrender to your lotus feet at every step by taking shelter of the best of rivers, the Ganges, which can deliver one from all sinful reaction. Tune में सीखेंगे line by line. मार्गन्ति यत्ते मुखपद्मनीडैः
मार्गन्त्यत्ते मुखपद्मनीडैः मार्गन्ति यत्ते मुखपद्मनीडैः मार्गन्त्यत्ते मुखपद्मनीडैः छन्दस्सु पर्णैर्ऋषयो विविक्ते छन्दस्वर्णैर्ऋषयो विविक्ते छन्दस्सु पर्णैर्ऋषयो विविक्ते छन्दस्वर्णैर्ऋषयो विविक्ते यस्याघमर्षोदसरिद्वरायाः वरायाः पदं पदं तीर्थपदप्रपन्नाः पदं पदं तीर्थपदप्रपन्नाः दो लाइन एक साथ मार्गन्ति यत्ते मुखपद्मनीडैः छन्दस्सु पर्णैर्षयो विविक्ते मार्गन्ति यत्ते मुखपद्मनीडैः छन्दस्सु पर्णैर्षयो विविक्ते यस्याघमर्षोदसरिद्वरायाः पदं पदं तीर्थपदप्रपन्नाः यस्याघमर्षोदसरिद्वरायाः पदं पदं तीर्थपदप्रपन्नाः पूरा श्लोक मार्गन्ति यत्ते मुखपद्मनीडैः छन्दस्सु पर्णैर्षयो विविक्ते यस्याघमर्षोदसरिद्वरायाः पदं पदं तीर्थपदप्रपन्नाः मार्गन्ति यत्ते मुखपद्मनीडैः ऋषयो One more time. मार्गन्ति यत्ते मुखपद्मनीडैः छन्दस्सु पर्णैर्षयो विविक्ते यस्याघमर्षोदसरिद्वरायाः पदं पदं तीर्थपदप्रपन्नाः मार्गन्ति यत्ते मुखपद्मनीडैः ऋषयो विविक्ते यस्याघमर्षोदसरिद्वरायाः पदं तीर्थपदप्रपन्नाः श्लोक 3.5.42 यत् श्रद्धया
यश्रद्धया श्रुतवत्या श्रुतवत्या च भक्त्या च भक्त्या समृज्यमाने समृज्यमाने हृदये हृदये अवधाय ज्ञानेन वैराग्य बलेन धीराः व्रजेम तत् ते अंघ्रि सरोज पीठम पीठम है पीठम हाँ हिंदी में देखा मैं अभी यत् श्रद्धया श्रुतवत्याय भक्त्या यश्रद्धया श्रुतवत्या च भक्त्या समृज्यमाने हृदये वधाय समृज्यमाने हृदये वधाय ज्ञानेन वैराग्य बलेन धीराः ज्ञानेन वैराग्य बलेन धीराः व्रजेम तत्तेङ्घ्रि सरोजपीठम् व्रजेम तत्तेङ्घ्रि सरोजपीठम् दो लाइन यत् श्रद्धया श्रुतवत्या च भक्त्या समृज्यमाने हृदये वधाय यश्रद्धया श्रुतवत्या च भक्त्या समृज्यमाने हृदये वधाय ज्ञानेन वैराग्य बलेन धीराः व्रजेम तत्तेङ्घ्रि सरोजपीठम् ज्ञानेन वैराग्य बलेन धीराः व्रजेम तत्तेङ्घ्रि सरोजपीठम् पूरा श्लोक यत् श्रद्धया श्रुतवत्याय भक्त्या समृज्यमाने हृदये वधाय ज्ञानेन वैराग्य बलेन धीराः व्रजेम तत्तेङ्घ्रि सरोजपीठम् यश्रद्धया श्रुतवत्या च भक्त्या समृज्यमाने हृदये वधाय ज्ञानेन वैराग्य बलेन धीराः तत्तेङ्घ्रि सरोजपीठम हाँ ट्रांसलेशन देखेंगे simply by hearing about your lotus feet with eagerness and devotion, and by meditating upon them within the heart, one at once become enlightened with knowledge, and on the strength of detachment, one becomes pacified. We must therefore take shelter of the sanctuary of your lotus feet. Line by line, सीखेंगे. यत् श्रद्धया श्रुतवत्या च भक्त्या यश्रद्धया श्रुतवत्या च भक्त्या Either you can say yat shraddhaya or yat shraddhaya. Okay. One more time. Yat shraddhaya shrutavatya cha bhaktya. यश्रद्धया श्रुतवत्या च भक्त्या
समृज्यमाने हृदये वधाय समृज्यमाने हृदये वधाय समृज्यमाने हृदये वधाय समृज्यमाने हृदये वधाय ज्ञानेन वैराग्यबलेन धीराः ज्ञानेन वैराग्येन धीराः ज्ञानेन वैराग्यबलेन धीराः व्रजेम तत्तेऽङ्घ्रिसरोजपीठम् व्रजेम तत्तेऽङ्घ्रिसरोजपीठम् दो लाइन यच्छ्रद्धया श्रुतवत्याय भक्त्या समृज्यमाने हृदये वधाय यच्छ्रद्धया श्रुतवत्य च भक्त्या समृज्यमाने हृदये वधाय समृज्यमाने हृदये वधाय ज्ञानेन वैराग्यबलेन धीराः व्रजेम तत्तेऽङ्घ्रिसरोजपीठम् वैराग्यबलेन ज्ञानेन वैराग्यबलेन धीराः व्रजेम तत्तेऽङ्घ्रिसरोजपीठम् पूरा श्लोक ध्यान से सुनकर अच्छी तरह से दोहरा। यच्छ्रद्धया श्रुतवत्या च भक्त्या समृज्यमाने हृदये वधाय ज्ञानेन वैराग्यबलेन धीराः व्रजेम तत्तेऽङ्घ्रिसरोजपीठम् समृज्यमाने हृदये वधाय बलेन धीराः One more time. यच्छ्रद्धया श्रुतवत्या च भक्त्या समृज्यमाने हृदये वधाय ज्ञानेन वैराग्यबलेन धीराः व्रजेम तत्तेऽङ्घ्रिसरोजपीठम् आज सीखा हुआ तीनों श्लोक का एक बार मेरे से पारायण होगा, ध्यान से सुन। 3.5.13 सा श्रद्धादानस्य विवर्धमाना
विरक्तिमन्यत्र करोति पुंसः हरे पदानुस्मृति निर्वृतस्य समस्त दुःखाप्ययमाशु धत्ते 3.5.41 मार्गन्ति यत्ते मुखपद्मनीडैः छन्दस्सु पर्णैर्षयो विविक्ते यस्यागमर्षोदसरिद्वरायाः पदं पदं तीर्थपदप्रपन्नाः 3.5.42 यच्छ्रद्धया श्रुतवत्या च भक्त्या समृज्यमाने हृदये बधाय ज्ञानेन वैराग्यबलेन धीराः व्रजेम तत्तेऽङ्घ्रिसरोजपीठम् रिपीट आफ्टर मी हरे कृष्णा हरे कृष्णा हरे हरे कृष्णा कृष्ण कृष्ण हरे हरे कृष्ण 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 हरे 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 राम हरे राम हरे राम हरे राम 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 हरे हरे राम राम हरे हरे कृष्ण हरे कृष्ण हरे कृष्ण प्रभु जी रिकॉर्डिंग स्टॉप हो गया और लाइव दिखा रहे